मङ्गलस्वस्तिवाचनम्। ओमानो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतासोद्भिदः देवानो यथा सदा मृदे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मद्विजूयतां देवाना रातिरभिनो निवर्तताम् देवानागुं शक्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं पितरमादितिं दक्षां शरीराम् अर्जमाणं वरुणगुं सोममश्विना सरस्वतीनः सुभगामयस्करता तन्नो वातो मायो भब्बातु भेकजन्तन्माता पृथिवी तत्पिताद्यौः दग्रावाणः सोमसुतो मायो भुवस्तादशविना शृणुतान् दृष्ण्याजुवम् कामीजानन् जगतस्तस्तु गतपातिन्धियञ्जिन्वमवसे हूमहे वयं पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदबधः स्वस्ताये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूका विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदशवा मरुतः वृष्णिमातरः शुभञ्जावानो विदधे भुजगमयः अग्निजिह्वामनवः शूरचक्रजो विषवेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षाभिर्यजतराः स्थिरैरङ्गैः तुष्टो वा गुंशस्तानुभिर्व्यसेमहि देवहितं जदायुः शतमेन्नु शरदो अन्तिदेवायत्रा निश्चकरा जरसं तनूनाम् उतराशो यत्र पितरो भवन्ति मानो मद्यारीरिकतायुर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना आदितिर्जातमादितिर्जानित्वां शुभमुहूर्तमस्तु शुभमुहूर्तमस्तु शुभमुहूर्तमस्तु। स्वस्ति वाचन के पश्चात देवताओं के नाम की पुष्पांजलि अर्पण करें। हरि ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रोर्गजाननः द्वादशैतानि नामानि यः पठेत् नुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। विघ्नवल्ली कुठाराय श्रीगणाधिपतये नमः। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्। येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः। स्मृतेः सकलकल्याणं भाजनं यत्र जायते। पुरुषं तमहं नित्यं व्रजामि शरणं हरिं।
सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिशन्तु नः सिद्धिं ब्रह्मेशा न जनार्दनाः विश्वेशं माधवं ढुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। श्रीमन्महागणाधिपतये नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। गुरुचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत् कर्मप्रधानदेवताभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः।